नमस्कार मित्राणि शुभसन्ध्या। शिक्षाशास्त्री प्रवेशपरीक्षार्थं ये केऽपि सिद्धतां कुर्वन्ति तेषां कृते तु सत्रमिदम् अत्यन्तं महत्त्वपूर्णं भवति एव। सत्रे वयं चर्चां कुर्मः संस्कृतव्याकरणस्य अत्यन्तं महत्त्वपूर्ण 30 प्रश्नानां विषये एव। विगतदिने अपि वयमेकं स्वतन्त्र प्राक्टीस् सेट् इत्यस्य व्यवस्थां कृतवन्तः। तत्र ये केऽपि भागं गृहीतवन्तः तेषां प्रश्नानां सम्प्रति वयं मूल्याङ्कनं कुर्मः, विश्लेषणं कुर्मः, जानीमः प्रत्येकप्रश्नस्य समुचित उत्तरं किं भवति, पुनश्च अन्य विकल्पाः अपि किमर्थम् अशुद्धानि सन्ति एतेषां विषये अपि चर्चां कुर्मः एव। पूर्वं वयं संस्कृतव्याकरणस्य परिभाषाविषये भवतु, पुनश्च संस्कृतव्याकरणस्य सन्धिविषये, स्वरसन्धि, व्यञ्जनसन्धि, विसर्गसन्धिविषये विस्तृतरूपेण पठितवन्तः एव। यदि एतत् सर्वं भवन्तः न दृष्टवन्तः, उपरि ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा भवन्तः द्रष्टुम् अर्हन्ति एव। सम्प्रति प्रारम्भं कुर्मः एव। पश्यामः प्रथमप्रश्नं भवति यणसन्धिसम्पर्के एव प्रश्नं भवति एव। अत्र प्रश्नं पृच्छति यणसन्धेः किम् उदाहरणं प्रदर्शयत। यणसन्धेः किम् उदाहरणम् अस्ति प्रदर्शयतु इति वदति एव। 4 विकल्पाः सन्ति। प्रत्येकं, भानुदयः, देवेन्द्रः, एकैकः। पश्यामः चेत् अत्र समुचितविकल्पं भवति एव प्रत्येकम् इति। समुचितविकल्पः अत्र किं भवति? प्रत्येकं यणसन्धेः उदाहरणं भवति। यण् इत्युक्ते किं? यण् इत्युक्ते ईकारात् परं यदि अन्य कश्चन वर्णः आगच्छति, ईकारात् परं यदि अन्य स्वरवर्ण अथवा अन्य स्वरवर्ण कश्चन आगच्छति, तत्र किं भवति? यकारस्य आगमनं भवति। ई स्थाने यकारस्य एव आगमनं भवति, एतदेव भवति यणसन्धिः इति। तथैव अत्र पदद्वयं भवति। प्रथमं पदं भवति प्रति, अनन्तरं द्वितीयं पदं भवति एकं। प्रतियुक्त एकं, प्रत्येकम्, एवं प्रकारेण शुद्धं भवति एव। अवगच्छन्ति इति चिन्तयामि। प्रतियुक्त एकं, प्रत्येकम् इति भवति। तथैव अन्येषां विकल्पानाम् अपि पश्यन्तु किं भवति पश्यन्तु। भानुदयः इति अस्ति एव। अपरम् उदाहरणमस्ति भानुदयः इति विकल्पः। भानुयुक्त उदयः, भानुदयः, अत्र दीर्घसन्धिः भवति, अतः अयं विकल्पः न भविष्यति एव। तथैव देवेन्द्रः इति अस्ति। देवयुक्त इन्द्रः, देवेन्द्रः, अत्र गुणसन्धिः भवति। देवेन्द्र मध्ये गुणसन्धिः भवति, अतः किन्तु अत्र तु यणसन्धिसम्पर्के पृच्छति, अतः अयं विकल्पः अशुद्धं भवति। अनन्तरं पृच्छति एकैकः, एकः युक्त एकः, एकः युक्त एकः, अतः अत्र किं भवति? वृद्धिसन्धिः भवति, अतः अयं विकल्पः अपि अशुद्धं भवति। अतः पश्यामः चेत् समुचितम् उत्तरं भवति यणसन्धेः उदाहरणं प्रत्येकम् इति। प्रतियुक्त एकं, प्रत्येकम्। परवर्ती प्रश्नं पश्यन्तु। द्वितीयप्रश्नः अस्ति रामं वन्दे इत्यस्मिन् पदे सन्धिः कः? एकं पदमस्ति रामं वन्दे इति। रामं वन्दे इति पदे अत्र सन्धिः किं भवति? गुणसन्धिः, पूर्वरूपसन्धिः, विसर्गसन्धिः, व्यञ्जनसन्धिः, एवं प्रकारेण 4 विकल्पाः एव अत्र सन्ति एव। ये केऽपि समुचित उत्तरं जानन्ति वक्तुम् अर्हन्ति एव। रामं वन्दे इत्यत्र शुद्धम् उत्तरं किं भवति? पश्यामः चेत् अत्र शुद्धम् उत्तरं भवति व्यञ्जनसन्धिः इति। न जानामि, तत्र प्राक्टीस् सेट् मध्ये बहवः छात्राः तत्र उल्लिखितवन्तः पूर्वरूपसन्धिः इति, किन्तु पूर्वरूपसन्धिः न भवति, अत्र भवति व्यञ्जनसन्धिः। व्यञ्जनसन्धेः अनुस्वारसन्धिः इति तत्र कश्चन भागः भवति, तस्यैव अंशः वर्तते एव। तस्मात् एव अयं प्रश्नः आगच्छति एव रामं वन्दे। एवं प्रकारेण भवति रामं युक्तवन्दे, रामं युक्तवन्दे किं भवति? रामं वन्दे। अनुस्वारसन्धिः एव कश्चन भागः भवति एव, उदाहरणं भवति। तथैव बहवः विकल्पाः सन्ति एव। बहवः प्रश्नः ग्रामं गच्छति, तत्र ग्रामं हलन्तस्य स्थाने अनुस्वारः एव भवति एव। सम्यक् उत्तरम् अत्र भवति व्यञ्जनसन्धिः इति। बहवः जनाः एव स्थापितवन्तः पूर्वरूपसन्धिः, तथापि अत्र शुद्धं भवति व्यञ्जनसन्धिः इति। परवर्ती प्रश्नं प्रति गच्छामः। वृद्धिसन्धेः उदाहरणम् एतत् चिन्वतु। वृद्धिसन्धेः किम् उदाहरणम् अस्ति एकवारं पश्यन्तु वा। विद्वज्जनः, दयार्थी, यथैव, जलोर्मि, एवं प्रकारेण 4 विकल्पाः सन्ति एव। विद्वज्जन, दयार्थी, यथैव, जलोर्मि। वृद्धिः कुत्र भवति? पश्यामः चेत् अत्र समुचित विकल्पं भवति एव यथैव। अत्र पदद्वयमस्ति। एकं भवति यथा, पुनश्च अस्ति एव। यथा एव, यथैव। किं भवति? अत्र वृद्धिः भवति, अनन्तरम् एकारागमनेन ऐकारस्य आदेशः भवति एव, अतः एतद् भवति वृद्धिसन्धेः कश्चन उदाहरणं भवति एव। किन्तु केचन अत्र जलोर्मि इत्यपि विकल्पमपि चितवन्तः, किन्तु जलोर्मि विकल्पः अत्र अशुद्धं भवति। किमर्थम्? अत्र गुणः भवति, अत्र वृद्धिसन्धितः प्रश्नमस्ति एव। अत्र गुण इति पृच्छति चेत् जलोर्मि इति शुद्धं भवति, किन्तु वृद्धिः पृच्छति चेत् यथैव एव सम्यक् उत्तरं भवति एव। गुण पृच्छति चेत् जलोर्मि शुद्धं भवति एव।
तथैव अन्यविकल्पाः अपि सन्ति पश्यन्तु विद्वज्जनः एतस्य सन्धिविच्छेदं कुर्मः चेत् विद्वत्युक्तजनः विद्वज्जनः व्यञ्जनसन्धिः भवति एव पुनश्च दयार्थी दयायुक्त अर्थी दयार्थी अत्र दीर्घसन्धिः भवति एव दयार्थी मध्ये दीर्घसन्धि विद्वज्जनमध्ये किं भवति व्यञ्जनसन्धि तथैव जथैव मध्ये वयं ज्ञातवन्तः एव वृद्धिः भवति जलोर्मि मध्ये गुणसन्धिः भवति एव अग्रे पश्यामः परवर्ती प्रश्नम् अधो लिखितेषु वृद्धिसन्धिं दर्शयत अधो ये विकल्पाः सन्ति एतेषु नाम कुत्र वृद्धिसन्धिः भवति न जानामि बहवः जनाः अत्र भिन्नं भिन्नं विकल्पं स्थापितवन्तः किमर्थं न जानामि पश्यन्तु अधो लिखितेषु वृद्धिसन्धिं दर्शयत सच्चित् पृच्छति मत्याशा षष्ठः अत्र चत्वारि विकल्पाः सन्ति तेषां सम्यक् उत्तरं भवति पृच्छति इति प्राच्छति इति भवति अत्र आकारस्य एव टङ्कणसमये एव विलुप्तः जातः एव अधोलिखितेषु वृद्धिसन्धिः कुत्र भवति प्राच्छति अत्र सन्धिः किं भवति प्रयुक्त ऋच्छति प्राच्छति इति शुद्धमेव भवति एव प्रयुक्त ऋच्छति प्राच्छति तथैव अन्येषामपि एकवारम् अवगच्छन्तु सच्चित् सत्युक्तचित् सच्चित् तथैव मत्यासा एतत् सच्चित् भवति व्यञ्जनसन्धेः उदाहरणं भवति मत्यासा भवति यणसन्धेः एव मतियुक्त आसा मत्यासा इति भवति एव तथैव षष्ठः ससयुक्तथः षष्ठः एवं प्रकारेण सर्वेषामेव नाम सन्धिविच्छेदमपि भवति एव प्रत्येकविकल्पस्य अपि समुचित उत्तरं ज्ञातव्यमेव वृद्धिसन्धिः कुत्र भवति पृच्छति प्रयुक्त ऋच्छति पृच्छति रु इत्यस्य आर् आदेशः भवति अनन्तरं उभयोः मेलनेन प्राच्छति इति रूपं शुद्धं भवति एव परवर्ती प्रश्नं प्रति गच्छामः पश्यामः किमस्ति अयादिसन्धिम् उदाहरणेन योजयत एतेषु कुत्र अयादिसन्धिः भवति अयादि इत्येकवारम् अवगच्छन्तु एव यत्र अय आदेशः भवति अय तथैव अब अनन्तरम् अस्ति आब एते चतुर् कस्य विकल्पे ए ऐ ओ औ एतेषां विकल्पे अय आय अब अव आदेशः भवति अयादिसन्धिम् इति तदेव उच्यते एव अयादिसन्धेः उदाहरणं कुत्र अस्ति एकवारं पश्यन्तु के के विकल्पाः सन्ति विष्णुव भानुर्देति साध्वा गच्छत हृदयोदार्यं पश्यामः चेत् एतेषु सम्यक् विकल्पः भवति तृतीयविकल्पः साध्वा गच्छ किं भवति साधो युक्त आगच्छ साध्वा गच्छ इति भवति एव ओकारस्य एव अव आदेशः भवति एव अन्येषां विकल्पानाम् एकवारं पश्यन्तु विष्णुयुक्त एव भानुरुदेति भानुः युक्त उदेति अत्र विसर्गसन्धिः भवति अतः अयं विकल्पः अपि न भविष्यति तथैव हृदयोयुक्त औदार्यम् अतः अयं विकल्पः अपि न भवति एव अत्र सम्यक् विकल्पः अतः भवति एव साध्वा गच्छ इति भवति एव एतद् सम्प्रति परवर्ती प्रश्नं प्रति गच्छामः व्यञ्जनसन्धेः उदाहरणं व्यञ्जनसन्धेः एतेषु कः किम् उदाहरणं सम्यक् भवति इति पृच्छति एव राजपुत्री रक्तश्वं जगन्नाथः विश्वेश्वर्यं साधूत्र कदाचित् उच्चारणे अत्र नाम किञ्चित् सामान्यसमस्या भवेत् एव पश्यामः चेत् व्यञ्जनसन्धेः किम् उदाहरणम् अस्ति एकवारं पश्यन्तु प्रथमविकल्पः राजपुत्री युक्त उक्तश्वं भवति अतः अयं विकल्पः न भवति एव यतोहि विसर्गः आगच्छति पुत्रैः अत्र अनन्तरम् अस्ति जगन्नाथः जगद्युक्तनाथः जगन्नाथः अयं विकल्पः सम्यक् भवति अनन्तरम् अस्ति विश्वैश्वर्यं विश्वयुक्त ऐश्वर्यं विश्वस्वर्यं भवति विश्वयुक्त ऐश्वर्यं भवति विश्वयुक्त ऐश्वर्यम् अतः अयं विकल्पः अपि न भवति एतत् स्वरसन्धेः उदाहरणम् अस्ति अनन्तरम् अस्ति साधुयुक्त अत्र साधोत्र एतदपि किं भवति विसर्गसन्धिः भवति अतः सम्यक् विकल्पः भवति जगन्नाथः जगद्युक्तनाथः जगन्नाथः तकारस्य नकार एव परिवर्तनं भवति सम्यक् विकल्पः अत्र भवति व्यञ्जनसन्धेः जगन्नाथ इति परवर्ती प्रश्नं पश्यन्तु ष्टुत्वसन्धिरेव अयम् एतेषु कः ष्टुत्वसन्धिः भवति धनुष्ठङ्कारः वागीशः वाङ्महिमा चतुरः एवं प्रकारेण चत्वारि विकल्पाः सन्ति एतस्य सम्यक् उत्तरं ये जानन्ति ते तु कामेण्ट् बाक्स् मध्ये निश्चयेन लिखन्तु पश्यामः चेत् अत्र समुचित उत्तरं भवति ष्टत्वसन्धिः ष्टत्व इत्युक्ते सकार यत्र आगमनं भवति नाम मूर्धन्यसकारस्य यत्र आगमनं भवति तत्र एव भवति अतः नाम निश्चयेन अत्र भवन्तः वक्तुम् अर्हन्ति एव धनुष्युक्तटङ्कारः धनुष्टङ्कारः इति
अत्र समुचितविकल्पः भवति धनुष्युक्तटङ्कारः धनुष्टङ्कारः ष्टत्वसन्धेः एव उदाहरणं भवति। अन्ये यथा अस्ति वागीसः वाग्युक्त ईशः वागीसः अस्ति, वाङ्युक्तमहिमा वाङ्महिमा भवति। सम्यक् विकल्पः अत्र भवति एव धनुष्युक्तटङ्कारः धनुष्टङ्कारः इति। परवर्ती प्रश्नं प्रति गच्छामः। निम्नलिखितेषु विसर्गसन्धिं निर्दशत्। एतेषु कुत्र विसर्गसन्धिः भवति एव। विष्णोः देवो नमति जगद्बन्धु पुनश्च अस्ति देवार्णं। सन्धिविच्छेदम् एकवारं कुर्वन्तु, सर्वेषाम् उत्तरं स्वयम् आगमिष्यति। देवार्णं देवयुक्त अर्णं देवार्णं भवति। एतत्तु सरसन्धिः भवति, दीर्घसन्धिः, अतः अयं विकल्पः अशुद्धं भवति। जगद्युक्तबन्धु जगद्बन्धु भवति, एतदपि व्यञ्जनसन्धि उदाहरणं भवति, अतः अयं विकल्पः अपि न भविष्यति। अनन्तरम् अस्ति देवः युक्तनमति देवो नमति, अतः अयं विकल्पः शुद्धं भवति। अतः सम्यक् उत्तरम् अत्र द्वितीयविकल्पः भवति एव। भवन्तः अत्रापि उत्तराणि लिखन्तु, अनन्तरमपि अत्र कामेण्ट् बाक्स् मध्ये अपि सूचयन्तु अन्तिमे भवन्तः कियत् अङ्कान् प्राप्तवन्तः। गौरीशः अस्य सन्धेः नाम भवतु। गौरीशः अत्र सन्धेः किम् अर्थमस्ति? एतद् गौरीशः किं सन्धिः अस्ति? गुणसन्धि, यन्त्व आदेशः, पररूपसन्धि, दीर्घसन्धि। पश्यामः चेत् अत्र प्रत्येकसन्धिविषये एकवारम् अवगच्छन्तु एव। गुणसन्धि, गुण कुत्र भवति? केचन वर्णाः सन्ति, यथा अ, अनन्तरम् इ, अकारात् परं यदि इकार अथवा उकार अथवा ऋकार आगच्छति तर्हि एतेषां किं भवति? गुण भवति। गुणमध्ये किं भवति? इकारस्य एकार भवति, पुनश्च उकारस्य ओकार भवति, तथैव ऋकारस्य अर आदेशः भवति एव। एतत् सर्वे किं भवन्ति? अरादेशः भवति। एतत् सर्वं गुणसन्धि उदाहरणं भवति। अतः अत्र तु तथैव किमपि न दृश्यते एव, अतः गुणसन्धि न भवति एव। परवर्ती प्रश्नं प्रति गच्छ। परवर्ती विकल्पं पश्यन्तु। यन्तादेशः सन्धि। एतस्मिन् विषये भिन्नरूपेण चर्चां कुर्मः। अत्र कुर्मः चेत् बहु समयः गच्छति, अतः सम्यक् उत्तरम् अत्र पश्यामः चेत् अत्र सम्यक् विकल्पः भवति दीर्घसन्धिः इति। दीर्घसन्धिः अस्ति गौरीयुक्त ईशः गौरीशः, अत्र सम्यक् विकल्पः भवति दीर्घसन्धिः इति। दीर्घसन्धिमध्ये एव अत्र परिवर्तनं भवति। परवर्ती प्रश्नं पश्यन्तु। तदैव इत्यत्र कः सन्धि? तदैव मध्ये किं सन्धि भवति? वृद्धिसन्धि, अवधारणार्थे पररूपं, यणसन्धि, गुणसन्धि। पश्यामः चेत् अत्र समुचितविकल्पं भवति वृद्धिसन्धि इति। वृद्धिसन्धिमध्ये किं भवति? एकारात् परम् अकारात् परम् अ अनन्तरं यदि किं भवति? एकारस्य आगमनं भवति, एकारस्य स्थाने किं भवति? ऐकार एव भवति एव। अ अनन्तरं यदि एकार आगच्छति ए स्थाने ऐ भवति एव। तथैव औ आगच्छति चेत् औ भवति। अतः सम्यक् विकल्पः अत्र भवति वृद्धिसन्धिः एव। तदा युक्त एव तदैव। वयं ज्ञातवन्तः एव किं भवति? अकारात् परं यदि एकारस्य आगमनं भवति तत्र किं भवति? ऐकार आदेशः भवति। अतः सम्यक् विकल्पः भवति वृद्धिसन्धिः इति। यणसन्धिमध्ये अकारस्य आगमनं भवति, गुणसन्धिमध्ये एकारस्य सृष्टिः भवति, ओकारस्य आगमनं भवति, पुनश्च अर् इति आगमनं भवति एव गुणमध्ये एव। अनन्तरम् इ उ रु आगच्छति चेत्। अस्तु, अत्र सम्यक् विकल्पः भवति वृद्धिसन्धिः इति। परवर्ती प्रश्नं प्रति गच्छामः। वागीसः अत्र कीदृशः हल् सन्धि? एकं पदमस्ति वागीसः। वागीसमध्ये कीदृशं सन्धि स्वरसन्धिः भवति? वागीसः अत्र स्वरसन्धिः व्यञ्जनसन्धिः भवति। हल् इत्युक्ते भवति व्यञ्जन एव। वागीसमध्ये कीदृशसन्धिः भवति एव? वागीसशब्दस्य सन्धिविच्छेदं कुर्वन्तु। वाक्युक्त ईशः वागीसः। अवगतवन्तः? वागीस इत्र सन्धिः किं भवति? वाक्युक्त ईशः वागीशः। च्युत्वसन्धि, टुत्वसन्धि, अनुनासिकसन्धि, जस्त्वसन्धि। पश्यामः चेत् अत्र समुचितविकल्पः भवति एव जस्त्वसन्धि। जस्त्वसन्धिमध्ये किं वदति? जस् प्रत्ययानां स्थाने झल् प्रत्ययः आगच्छन्ति। इत्युक्ते वर्णानां पदस्य यदि प्रथमपदस्य यदि अन्तिमवर्णः वर्गस्य प्रथम द्वितीय तृतीय चतुर्थवर्णः भवति चेत् तत्र किं भवति? वर्गस्य तृतीयवर्णः एव आगच्छति। अत्र किम् अस्ति? वाक् युक्त ईशः अस्ति। वाक् युक्त ईशः अत्र भवति। वाक् अत्र प्रथमवर्णः भवति। एतस्य तृतीयवर्णः किं भवति? वर्गस्य ग इति भवति एव। वाग् युक्त ईशः वागीसः एव शुद्धं भवति एव। परवर्ती प्रश्नं प्रति गच्छन्तु। रामं वन्दे इत्यत्र कः सन्धि? पूर्वमपि एतत् प्रश्नं वयं दृष्टवन्तः एव। तत्र प्रश्नं किञ्चित् भिन्नरूपेण आसीत्, अत्रापि प्रश्नः किञ्चित् भिन्नरूपेण अस्ति, किन्तु समानः एव प्रश्नः अस्ति। रामं वन्दे इत्यत्र कः सन्धिः अस्ति? परसवर्णसन्धि, छत्वसन्धि, अनुस्वारसन्धि, चत्वसन्धि।
पश्यामः चेत् अत्र समुचितविकल्पं भवति व्यञ्जनसन्धितः एव नाम प्रश्नः अस्ति, अतः भवति अनुस्वारसन्धिः इति। रामं वन्दे इत्यत्र कः सन्धिः भवति? अनुस्वारसन्धिः एव रामं वन्दे मध्ये भवति एव। परवर्ती प्रश्नं प्रति गच्छन्तु। सुगणिशः इत्यत्र कः सन्धिः? सुगणिशः इत्यत्र कः सन्धिः भवति? धुडागमसन्धि, सत्त्वसन्धि, तुगामसन्धि, डमुडामडसन्धि। पश्यामः चेत् तत्र समुचितविकल्पं भवति एव चतुर्थविकल्पः एव डमुडागमसन्धिः इति भवति एव। परवर्ती प्रश्नं प्रति गच्छन्तु। षष्ठः अत्र सन्धिः कः? विसर्गसन्धि, व्यञ्जनसन्धि, वृद्धिसन्धि, यणसन्धि। पश्यामः चेत् अत्र समुचितविकल्पं भवति। ततः पूर्वं पश्यन्तु, एतस्य षष्ठ इत्यस्य सन्धिविच्छेदः किं भवति? षष्ठ इत्यस्य भवति साक्ष् जुक्त थः, सस् जुक्त थः, एवम् एव एतस्य सन्धिविच्छेदः भवति सस् जुक्त थः षष्ठ इति भवति एव। अत्र स्वरवर्णस्य आगमनं नास्ति, अतः यणसन्धिः अथवा वृद्धिसन्धिः न भविष्यति, यतोहि न तु प्रथमवर्णस्य अन्तिमवर्णः अस्ति स्वरवर्णः, न हि द्वितीयपदस्य प्रथमवर्णस्वरः अस्ति, अतः यण् अथवा वृद्धिः तु न भवति। विसर्गवर्णस्य एव आगमनं नास्ति, विसर्गस्य आगमनं न भवति, अतः विसर्गसन्धिः अपि न भवति इति पश्यामः चेत् अत्र समुचितविकल्पं भवति एव व्यञ्जनसन्धिः इति। नाम सस् जुक्तथः षष्ठः व्यञ्जनसन्धेः एव उदाहरणं भवति एव। परवर्ती प्रश्नं पश्यन्तु। हरये, हरये इत्यत्र यण् सन्धिः वा? हरये इत्यत्र यण् सन्धिः भवति वा? यण् इत्युक्ते अत्र यकारस्य आगमनं भवति। एतत् सम्यक् अस्ति वा? न हि सम्यक् एव। आं सत्यम्, एतत् अशुद्धं भवति एव। गुणसन्धिः एतदपि न भवति। किं भवति तर्हि? अयादिसन्धिः। हरये इत्यत्र यण् सन्धिः स्थाने किं भवति? अयादिसन्धिः भवति एव। कथं भवति एकवारम् अवगच्छन्तु एव। अयादि इत्युक्ते अयवर्णस्य आगमनं भवति एव। अत्र किं भवति? हरे, हरे जुक्त ए, हरये, हरये एवं प्रकारेण तस्य रूपं भवति एव। सम्यक् विकल्पः भवति अयादिसन्धिः इति। हरये मध्ये अयादिसन्धिः भवति। परवर्ती प्रश्नः अस्ति। इहस्तावेव इत्यत्र सन्धिः कः? इहस्तावेव इत्यत्र कः सन्धिः भवति? गुणसन्धिः अथवा अयादिसन्धिः, दीर्घसन्धिः, यणसन्धिः। समुचितविकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। इहस्तावेव इत्यत्र कः सन्धिः भवति इति प्रश्नं करोति एव। अत्र पश्यामः चेत् गुणसन्धिः तु न भवति। गुण इत्युक्ते किं भवन्तः जानन्ति एव। गुण इत्युक्ते अत्र भवति अवर्णस्य अनन्तरं यदि इकार उकार एते सर्वे आगच्छन्ति चेत् तेषां परिवर्तनं भवति, तेषां गुणः भवति एव, एकारे ओकारे एव। अतः गुणसन्धिः न भवति एव। ते किं भवति? अयादिसन्धिः एव भवति। दीर्घसन्धिमध्ये वर्णस्य दीर्घः भवति, यणसन्धिमध्ये यकारस्य आगमनं भवति। अतः सम्यक् विकल्पः अत्र अयादिसन्धिः इति भवति एव। इहस्तावेव अत्र का सन्धिः भवति? अयादिसन्धिः भवति एव। सम्प्रति परवर्ती प्रश्नं पश्यन्तु। सच्चित् इत्यस्मिन् कः सन्धिः भवति? सच्चित् मध्ये कः सन्धिः भवति? छत्वसन्धि, ऋत्वसन्धि, ष्टुत्वसन्धि, श्चुत्वसन्धि। समीचीनं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र प्रश्नं करोति एव। सच्चित् इत्यस्मिन् कः सन्धिः भवति? पश्यामः चेत् अत्र सम्यक् उत्तरं भवति एव श्चुत्वसन्धिः। पश्यामः चेत् तत्र किं भवति? सम्यक् विकल्पः भवति श्चुत्वसन्धिः एव भवति एव। भवन्तः द्रष्टुम् अर्हन्ति अपि। श्चुत्वसन्धिः सत् जुक्त चित् सच्चित् एतत् सन्धिविच्छेदं कुर्वन्ति चेत् किं भवति? सत् अनन्तरं किं भवति? चित्। सत् अनन्तरं यदि सत् जुक्त चित् सच्चित् एव भवति एव। श्चुत्वसन्धिमध्ये किं वदति? स्तोनुश्चु इत्युक्ते दन्त्यस अनन्तरं यदि दन्त्यस पुनश्च तवर्गात् परं यदि च वर्गस्य आगमनं भवति तत्र किं भवति? चस्य एव आगमनं भवति। अतः सत् जुक्त चित् सच्चित् एव शुद्धरूपं भवति एव। परवर्ती प्रश्नं प्रति गच्छन्तु। बहुनेच्छति, बहुनेच्छसि इत्यस्य सन्धिविच्छेदः कथं भवति? बहुनेच्छति इति पश्यामः चेत् तत्र सन्धिविच्छेदः किं भवति? बहुना इच्छसि, बहुना इच्छसि, बहुनेच्छसि एव भवति एव। बहुनाच्छसि तु नास्ति एव। बहुनच्छसि अपि अत्र सन्धिः न भवति। बहुनेच्छसि अपि, बहुने जुक्तच्छसि एतदपि न भवति। यदि पश्यामः चेत् तत्र समुचितविकल्पः भवति बहुना इच्छसि, बहुनेच्छसि इत्येव शुद्धम् उत्तरम् अत्र भवति एव।
अत्र कः सन्धिः भवति एतदपि ज्ञातव्यमस्ति। पश्यन्तु अत्र आकारः अस्ति, आकारात् परम् इकारः भवति। तर्हि किं भवति एतयोः यदा योगः भवति तदा गुणसन्धिः भवति। अतः बहुना नेच्छसि अत्र कः सन्धिः अभवत् एव, गुणसन्धिः एव अभवत् एव। अग्रे गच्छामः, परवर्ती प्रश्नं प्रति पश्यामः। बहुनेच्छसि किं भवति, बहुना युक्त इच्छसि बहुनेच्छसि। एतेषां प्रश्नान् अपि भवन्तः प्राप्तुम् अर्हन्ति। यदि भवन्तः टेलिग्राम् समये प्रविशन्ति तर्हि तदा भवन्तः प्रश्नान् अपि प्राप्तुम् अर्हन्ति एव। दर्शयाम्यहं विघटेत् इत्यस्य सन्धिविच्छेदं कुरु। दर्शयाम्यहम् एतस्य पदस्य सन्धिविच्छेदं कुर्मः चेत् किं भवति। दर्शय अहं कुर्मः चेत् दर्शयाहं भवति। दर्शयकारे एव आकारस्य आगमनं भवति, अतः अशुद्धं भवति। दर्शयामि हम् एतदपि न भवति एव। दर्शयामि युक्त अहं पश्यामः चेत् एतत् शुद्धम् उत्तरं भवति। दर्शयामि युक्त अहं, दर्शया अहम् एतदपि न भवति एव। अत्र कः सन्धिः भवति, दर्शयामि युक्त अहम् एतद् ज्ञातवन्तः एव। दर्शयाम्यहम् एतस्य सन्धिविच्छेदं भवति दर्शयामि युक्त अहं, किन्तु अत्र कः सन्धिः भवति एतदपि ज्ञातव्यम् अस्ति। पश्यामः चेत् अत्र कस्य आगमनम् अस्ति, हर्षैकारस्य स्थाने यकारस्य आगमनं भवति, अतः अत्र सन्धिः भवति यण् सन्धिः इति। इको यणाचि एतत् सूत्रानुसारं किं भवति, अत्र यण् सन्धिः एव भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। ह्यसनम् इत्यस्य विच्छेदः कथं भवति। ह्यसनम् इत्यस्य विच्छेदं कथं भवति। ह्यजुक्त आसनं, हिजुक्त आसनं, हिजुक्त आजुक्त आसनं, ह्यजुक्त सनम् इति पश्यामः चेत् अत्र समुचितविकल्पं भवति एव। किं भवति अत्र समुचितविकल्पः, हिजुक्त आसनं ह्यासनम् इति भवति एव। अत्र सन्धिः किम् अस्ति, यण् सन्धिः। अत्रापि तथैव यण् सन्धिः एव अस्ति। पश्यन्तु हकार मध्ये किम् अस्ति, हर्षैकार अस्ति। हर्षैकार पुनश्च अनन्तरं स्वरवर्णः अस्ति इ पुनश्च आ, एतयोः मेलनेन यकारस्य एव आगमनं भवति। आकार अस्ति, अतः आकारस्य योजनम् अभवत्। अतः ह्यासनं, हिजुक्त आसनं ह्यासनम् इति शुद्धं रूपं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। 21तमः प्रश्नः अस्ति एव। खल्वेषः सन्धिं कुरुत। खल्वेष एतस्य पदस्य भवन्तः सन्धिं कुर्वन्तु एव। खल्वजुक्त एषः, खल्वजुक्त एषः, खलुजुक्त एषः, खल्वेजुक्त एषः, खलुजुक्त ईशः। पश्यामः चेत् अत्र समुचितविकल्पः भवति खलुजुक्त एषः खल्वेषः, खलुजुक्त एषः खल्वेषः एव शुद्धं रूपम् अत्र भवति एव। जनाः खलुजुक्त ईशः अपि चयनं कुर्वन्ति, किन्तु अशुद्धं भवति। एतदपि ज्ञातव्यमस्ति। खलुजुक्त एषः अत्र कः सन्धिः भवति, अत्र गुणसन्धिः भवति एव। गुणसन्धिमध्ये किम् अस्ति नाम, क्षम्यताम्, अत्र किं भवति, यण् सन्धिः भवति। ऊकारात् परं किं भवति, अत्र ऊकारात् परं यदि अन्यस्वरवर्णः आगच्छति, यथा अ अत्र अस्ति, एतयोः अ तु नास्ति, ए अस्ति। उ अनन्तरं किम् अस्ति, ए अस्ति। उ पुनश्च ए, एतयोः मेलेन व इति वर्णस्य आगमनं भवति। उ अनन्तरं यदि अन्यस्वरवर्णः आगच्छति तत्र किं भवति, वकारस्य आगमनं भवति एव। गुण इति प्रारम्भिकसमये उक्तवान् भ्रमवशात्, किन्तु अत्र सम्यक् भवति एव यण् इति। परवर्ती प्रश्नं प्रति गच्छामः। 22 प्रश्नः अस्ति। इव भाति, इव भाति अत्र सन्धिविच्छेदं करोतु एव। इबाव जुक्त भाति, इबजुक्त अबभाति, इबजुक्त आपभाति, इबावजुक्त अभाति। एतत् कदापि न भविष्यति, यतो विसर्गः अस्ति एव। एतत् प्रथमं विकल्पमपि न भवति, इबावजुक्त भाति एतदपि न भवति। पश्यामः चेत् अत्र समुचित विकल्पं भवति एव, इबजुक्त अबभाति। परवर्ती प्रश्नं प्रति गच्छामः। तातपादै रुदीयते सन्धिविच्छेदं करोतु एव। तातपादै रुदीयते इति पश्यामः चेत् अत्र सम्यक् उत्तरं भवति तातपादैः युक्त उदीयते। अत्र किं भवति, विसर्गसन्धिः भवति एव। विसर्गात् परं यदि अन्यस्वरवर्णः आगच्छति चेत् तत्र किं भवति, ऋकारस्य आगमनं भवति। रकारस्य एव आगमनं भवति विसर्गस्य स्थाने। पुनश्च परवर्ती उकारस्य योजनम् अपि भवति रकारे, अतः तातपादै युक्त उदीयते। नैकः अपि प्रथमं विकल्पं चितवन्तः, किन्तु प्रथमं विकल्पः तातपादै एतयोः योजनं कर्तुं न पारयति, अतः सम्यक् विकल्पः अत्र भवति तातपादै युक्त उदीयत्। परवर्ती प्रश्नं प्रति गच्छामः। 24 प्रश्नः अस्ति। तदैतत्थं विभजयत। एतदपि बहु सम्यक् प्रश्नः अस्ति एव। एतस्य उत्तराणि अपि बहु जनाः अशुद्धं कृतवन्तः। अत्यन्तः सरलः प्रश्नः एव अस्ति। तदा एतदर्थं, तत् एतर्जुक्त अर्थं, तदैतर्थं, तदा जुक्त एतर्जुक्त अर्थं। पश्यामः चेत् अत्र समुचितं विकल्पं भवति, उत्तरं भवति। पश्यामः चेत् अत्र समुचितविकल्पं भवति एव।
चतुर्थविकल्पः एव तदा जुक्त एतद् जुक्त अर्थम् इति किमर्थम् एकवारम् अवगच्छन्तु आकारात् परम् एकारः अस्ति एतयोः मेलनेन ऐकारस्य आगमनं भवत्येव पुनश्च अत्र किमस्ति दकार अस्ति दकारात् परं पुनश्च अस्ति चेत् द योजयित्वा दकारः भवति किन्तु एतत् स्थाने एतदेव शुद्धं भवति त अनन्तरम् अ अस्ति अतः त अनन्तरम् अ एतयोः मेलनेन द इति भवत्येव अतः सम्यक् विकल्पः अत्र भवति चतुर्थविकल्पः बहुजनाः ख इति विकल्पं चितवन्तः क इति विकल्पं चितवन्तः किन्तु सम्यक् उत्तरम् अत्र भवति चतुर्थविकल्पः एव तदा जुक्त एतद् जुक्तार्थं तदर्थं परवर्ती प्रश्नं प्रति गच्छामः परवर्ती प्रश्नः अस्ति मध्वास्वादनं सन्धिविच्छेदं कुरु मध्वास्वादनं मधु बाजुक्तादनं मधुजुक्तस्वादनं मध्वाजुक्तस्वादनं मधुजुक्त आस्वादनं पश्यामः चेत् अत्र समुचितविकल्पः भवति चतुर्थविकल्पः एव कथं पश्यन्तु एव यणसन्धिद्वारा एव भवति यथा पश्यन्तु मधु मध्ये किमस्ति उकारः अस्ति अनन्तरम् आकारः अस्ति उ अनन्तरं यदि अन्यस्वरवर्णः आगच्छति एतयोः मेलनेन कस्य वर्णस्य सृष्टिः भवति वकारस्य एव उ पुनश्च अ एतयोः मेलनेन वकारस्य आगमनम् अभवत् एव अनन्तरम् इदानीं योजयन्तु मधु अनन्तरं किं हलन्तः आसीत् तदनन्तरं वकारस्य योजनं मध्वा अभवत् अनन्तरं सर्वान् योजयित्वा लिखन्तु मध्वास्वादनम् इति एव अभवत् एव पदमेव सम्यक् विकल्पः अत्र पश्यामः चेत् सम्यक् विकल्पः भवति चतुर्थविकल्पः एव परवर्ती प्रश्नं प्रति गच्छामः सर्वोपमम् इत्यस्य सन्धिविच्छेदं कः सर्वोपमम् इत्यस्य सन्धिविच्छेदं किं भवति सर्वजुक्त औपमं सर्वजुक्त उपमं सर्वोपमं सर्वजुक्तपमं पश्यामः चेत् अत्र सम्यक् विकल्पः भवति द्वितीयविकल्पः एव सर्वजुक्त उपमं सर्वोपमम् इति अकारात् परम् उकारस्य आगमनमस्ति अतः अत्र परिवर्तनं भवति सर्वजुक्त उपमं सर्वोपमम् इति अत्र किं कः सन्धिः भवति गुणसन्धिः एव भवति एव परवर्ती प्रश्नं प्रति गच्छन्तु देवर्णं सन्धिविच्छेदं भवति देवर्णम् अत्र कः सन्धिविच्छेदः अस्ति एव देवजुक्तऋणं देवजुक्त अर्णं देवाजुक्तर्णं देवाजुक्त अर्णं पश्यामः चेत् अत्यन्तः सरलः प्रश्नः अस्ति देवजुक्तऋणं देवऋणम् अत्रापि तथैव समानरूपेण एव वृद्धिसन्धिः एव भवति देवजुक्तऋणं देवर्णम् इति भवति एव परवर्ती प्रश्नं प्रति गच्छन्तु दिग्गजः दिग्गजः इति पदस्य किं सन्धिविच्छेदं भवति एव दिक्जुक्तगजः दिग्जुक्तगजः दिक्जुक्तगजः दिशजुक्तगजः दिग्जुक्तगजः पश्यामः चेत् अत्र समुचितविकल्पः भवति एव दिक्जुक्तगजः दिग्गजः इति जष्ट्वसन्ध्यनुसारं भवति दिक्जुक्तगजः दिग्गजः व्यञ्जनसन्धिः कश्चन भागः भवति एव जष्ट्वसन्धि तदनुगुणं भवति दिक्जुक्तगजः दिग्गजः इति सम्प्रति परवर्ती प्रश्नं प्रति गच्छामः जानन्ति इति चिन्तयामि दिग्गजुक्तगजः तु न भवति एव एतदपि समानविकल्पः अस्ति अतः न भवति किन्तु अत्र सम्यक् विकल्पः दिग्जुक्तगजः दिग्गजः इति भवति एव सम्प्रति परवर्ती प्रश्नं प्रति गच्छामः निर्माणकार्यण्यैव एतस्य सन्धिविच्छेदं किं भवति अत्यन्तः सरलः प्रश्नः अस्ति एव चत्वारः अपि सन्ति निर्माणकार्याणि युक्त एव निर्माणकार्यण्यैव निर्माणकार्ययुक्त अन्यैव निर्माणकार्ययुक्त अन्यैव पश्यामः चेत् एतस्य सन्धिविच्छेदं किं भवति प्रथमविकल्पः एव अस्ति निर्माणकार्याणि युक्त एव निर्माणकार्याण्यैव सन्धिः अस्ति यणसन्धि इकारात् परम् अन्यस्वरवर्णः अस्ति अतः इकारस्य स्थाने इकारस्य आगमनं भवति अनन्तरं परवर्ती स्वरवर्णस्य एव योजनं भवति अतः सम्यक् विकल्पः अत्र प्रथमविकल्पे भवति पुनश्च सन्धिविषये अपि ज्ञातव्यमेव अत्र कः सन्धिः भवति यणसन्धिः भवति एव स्वरसन्धितः एव प्रश्नः अस्ति यणसन्धिः एव भवति निर्माणकार्यण्यैव निर्माणकार्याणि युक्त एव निर्माणकार्यण्यैव सम्प्रति परवर्ती तथा अन्तिमं प्रश्नं पश्यामः एव यावज्जीवम् इत्यस्य सन्धिः कः यावत् जुक्त जीवं यावच्च जीवं यावज्जीवं यावद्जीवम् अत्रापि बहुजनाः चतुर्थविकल्पमेव चितवन्तः किन्तु पश्यामः चेत् अत्र समुचितविकल्पः भवति प्रथमविकल्पः एव यावत् युक्तजीवं यावज्जीवं तत्रापि चार्वाकदर्शने अपि उल्लिखितः अस्ति यावज्जीवेत् सुखेन जीवेत् इति भवतु नाम यावद्युक्तजीवं यावज्जीवम् इति भवत्येव
मित्राणि एते एव प्रश्नाः अद्यतन आसन् एव येषां सम्पर्के वयं सम्प्रति चर्चितवन्तः। पुनश्च मिलामः आगामिसत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं, जयतु संस्कृतं, जयतु वदतु संस्कृतं। वन्दे मातरं। धन्यवादः मित्राणि। पुनः मिलामः। पुनश्च इतोपि प्रश्नानाम् अपि अभ्यासं कुर्मः।